षष्ठः पाठः भीमाकारं पश्यामः। कथानुसारं चित्राणि संख्यानां साहाय्येन क्रमीकरोतु अवतारयतु च। जन्मना एव मानवाः यात्राकुतुकिनः भवन्ति। देशान्तरगमनाय अस्माकं पूर्वजाः महान्तः उत्साहिनः आसन्। यात्राभिः नूतनानुभवान्, नव्यज्ञानानि, मानसोल्लासं, स्वजीवनविजयं च अनायासं सम्पादयामः। अद्य वयम् एकां यात्रां कुर्मः। छात्राः अध्यापिकया सह विद्यालयात् विनोदयात्रायै गुरुवायूर् आनक्कोट्टां गच्छन्ति। तत्र प्रवृत्तं सम्भाषणं शृणुमः। मालविका: पश्यतु तारे, तत्र भीमाकारो गजः अस्ति। तारा: आम्, सुन्दरोऽयं गजः, पर्वत इव दृश्यते। जोसफः: पश्यतु, शूर्पवत् कर्णौ, स्तम्भवत् पादाः च। अरविन्दः: अस्य दीर्घा पीना च शुण्डा आश्चर्यं जनयति। रहीमः: पश्य, तत्र एको गजः नृत्यति। मीरा: मान्ये, एकस्य गजस्य मस्तकात् जलं स्रवति, तत् कुतः? अध्यापिका: समीचीनः प्रश्नः, तत् मदजलमेव। इतोप्यधिकं ज्ञातुं हस्तिपं पृच्छामः। आगच्छन्तु। अध्यापिका: भो हस्तिप, किं नाम मदजलं? हस्तिपः: तत्तु गजस्य मदावस्थायां तस्य मस्तकात् जातं द्रावकं भवति। अरुणः: अत्र कति गजाः सन्ति? हस्तिपः: इदानीम् 40 गजाः सन्ति। रसीना: गजः प्रतिदिनं स्नानं करोति किम्? हस्तिपः: आम्, नूनं गजवत् स्नानमाचरेत् इति वचनं प्रथितमेव। अध्यापिका: आम्, सत्यम्। अनन्या: मम मातामही गजगीतं पाठितवती। मन्दं पुरतश्चरति गजः, पर्वतकायो भवति गजः, शुण्डादण्डं धरति गजः, इक्षोर्दण्डं वहति गजः। सम्भाषणानन्तरं सर्वे छात्राः एकीभूय इदं गीतम् उच्चैः आलपन्ति। तदनु यात्रां समाप्य ते विद्यालयं प्रतिगच्छन्ति।